अस्मिन् दिवसे वाहस्यां रात्रास्मिन् मंगलमण्डपाभ्यन्तरे स्वस्ति श्रीमतः शुक्लयजुर्वेदान्तर्गतमादानन्दिकात्यां सूत्रः बिरनाग्राम निवासिनः खरपत्तु वनवासी अवरुणः प्रपुत्रः शुक्लयजुर्वेदान्तर्गतमादानन्दिकात्यां सूत्रः दीप्रवरः कौशिकगोत्रः साति वनवासी अवरुणः पौत्रः शुक्लयजुर्वेदान्तर्गतमादानन्दिकात्यां सूत्रः प्रवरः मिठाई वनवासी अवरुणः पुत्रः राजू नाम वरायः अस्मिन्नः विवाह कर्मणि ओम शुक्लयजुर्वेदान्तर्गत मादानन्दिकात्यां सूत्रः प्रवरः रामजी वनवासी अवरुणः पौत्रिः शुक्लयजुर्वेदान्तर्गत मादानन्दिकात्यां सूत्रः शिवरीग्राम निवासिनः चंद्रमा वनवासी अवरुणः पुत्रिः ओम शुक्लयजुर्वेदान्तर्गत